भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः। भूतात्मा परमात्मा च मुक्तानां परमागतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगविदां नेता प्रधानः पुरुषेश्वरः। नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वः शिवस्थाणुर्भूताधिर्निधिरव्ययः। सम्भवो भवनो भर्ता प्रभवः प्रभुरीश्वरः। स्वयंभू शम्भुरादित्य पुष्कराक्षो महस्वनः। अनादिनिधनो धाता विधाता धर्तुरुत्तमः। अप्रमेयो ऋषिकेशः पद्मनाभोऽमरप्रभुः। विश्वकर्मा मनुस्त्वष्टस्तविष्टस्तविरो ध्रुवः। अग्राह्यः शाश्वतः कृष्णो लोहिताक्षप्रतर्दनः। प्रभूतस्त्रिककुद्धाम पवित्रं मङ्गलं परम्। ईशानप्राणदप्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः। हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः। अनुत्तमो दुराधर्ष कृतज्ञ कृतिरात्मवान्। सुरेश शरणं शर्म विश्वरेता प्रजाभवः। अहः संवत्सरो व्यालप्रत्ययः सर्वदर्शनः। वसः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः। वृषाकपिरमेयात्मा सर्वयोगविनिश्रितः। वसुर्वसुमना सत्यः समात्मा संमितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। रुद्रो बहुशिरा भभ्रुर्विश्वयोनिः शुचिश्रवाः। अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः। सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः। वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः। लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः। चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्रश्चतुर्भुजः। भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः। अनगो विजयो जेता विश्वयोनिः पुनर्वसुः। उपेन्द्रो वामनप्रांशुरमोघः शुचिरूर्जितः। अतीन्द्रसङ्ग्रहः सर्गो धृतात्मा नियमो यमः। वेद्यो वैद्यः सदा योगी वीराहो माधवो मधुः। अतीन्द्रियो महामायो महोत्साहो महाबलः। महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः। अनिर्देश्य वपुः श्रीमानमेयात्मा महाधृधृक्। महेश्वासो महीभर्ता श्रीनिवासः सतं गतिः। अनिरुद्धः सुरानन्दो गोविन्दो गोविन्दाम्पतिः। मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः। हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः। अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः। अजो दुर्मर्शनः शास्ता विश्रुतात्मा सुरारिः। गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः। निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः। श्रीमन्यायो नेतः समीरणः। सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात्। आवर्तनो निवृत्तात्मा संवृतः सम्प्रतर्दनः। अहः संवर्तको वाणिरनिलो धरणीधरः। सुप्रसाद प्रसन्नात्मा विश्वधृक् विश्वभुक् विभुः। सत्कर्ता सत्कृतः साधुर्जानुर्नारायणो नरः। असंख्येयो प्रमेयात्मा विशिष्ट शिष्टकृत् शुचिः। सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्धि साधनः। वृषाहि वृषभो विष्णु वृषपर्वा वृषोदरः। वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः। सुभुजो दुर्धरो वग्नि महेन्द्रो वसुदो वसुः। नैकरूपो बृहत् रूपा शितिविष्टप्रकाशनः। ओजस्तेजोद्युतिधर प्रकाशात्मा प्रतापनः। ऋद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भस्कराद्युतिः। अमृतांशुद्भवो भानुशशबिन्दुसुरेश्वरः। औषधं जगतः सेतु सत्यधर्मपराक्रमः। भूतभव्यभवन्नाथ पावनः पावनो नलः। कामः कर्मकृत्कान्तः कामः कामप्रदः प्रभुः। युगादिकृत्युगावर्तो नैकमायो महाशनः। अदृश्यो व्याप्तरूपश्च सहस्रजिदनन्तजित्। इष्टो विशिष्ट शिष्टेष्ट शिखण्डी नहुषो वृषः। क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः। अच्युतप्रथितप्राणप्राणदो वासवानुजः। अपांनिधिरधिष्ठानमप्रमत्तप्रतिष्ठितः। स्कन्दस्कन्दधरो धुर्यो वरदो वायुवाहनः। वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः। अशोकस्तरणस्तारशूरः शौरिर्जनेश्वरः। अनुकूलशतावर्तः पद्मी पद्मनिभेक्षणः। पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत्। महर्धिर्वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः। अतुलशरभो भीमः समयज्ञो हविर्हरिः। सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः। विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः। महीधरो महाभागो वेगवानमिताशनः। उद्धवः क्षोभनो देवः श्रीगर्भः परमेश्वरः। गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः। परर्धि परमस्पष्टतुष्टः पुष्टशुभेक्षणः। रामो विरामो विरजो मार्गो नेयो नयो नयः। वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः। वैकुण्ठः पुरुषः प्राणप्राणदप्रणवपृतुः। हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरधोक्षयः। ऋतुः सुदर्शनकालः परमेष्टि परिग्रहः। उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः। विस्तारस्तवरस्तानुप्रमाणं बीजमव्ययम्। अर्थो नर्थो महाकोशो महाभोगो महाधनः। अनिर्विनस्तविष्टो भूर्धर्मयूपो महामकः। नक्षत्रनेमिर्नक्षत्रि क्षामः क्षामः समीहनः। यज्ञैज्ञो महेज्ञश्च क्रतुः सत्रं सतं गतिः। सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम्। सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत्।